वेलकम टू ईपीजी पाठशाला। ईपीजी पाठशालायां सर्वेभ्यः हार्दं स्वागतं समर्पयामः। मम नाम जयरामकृष्णः इति तिरुपतिस्थ राष्ट्रीयसंस्कृतविद्यापीठस्य व्याकरणविभागे आचार्योऽस्मि। सम्प्रति लघुशब्देन्दुशेखरे स्त्रीप्रत्ययप्रकरणम् अवीभावप्रकरणं च समाश्रित्य यत् दशमं पत्रं प्रवर्तते तत्र एतावत्पर्यन्तं 32 पाठैः स्त्रीप्रत्ययप्रकरणं समाप्तं। सम्प्रति अवीभावप्रकरणम् आरभ्यते। तत्र आदौ समासवृत्तिस्वरूपविचारः इत्यंशम् आश्रित्य अयं पाठः भविष्यति। अस्य पाठस्य मुख्याः अंशाः भवन्ति यथा प्रस्तावना, उपोद्घातः, समासशब्दार्थः तद्भेदाः, समर्थसूत्रे पदविधित्वविचारः, सामर्थ्यस्य द्वैविध्यं, समासादौ एकार्थीभावरूपमेव सामर्थ्यं, भाष्यप्रामाण्येन जहदजहत्स्वार्थापक्ष निरूपणम् अन्ते पाठस्य सारः इत्येते अंशाः अस्मिन् पाठे प्रामुख्यं वहन्ति। अतीते पाठे ऊरूत्तरपदादौपम्ये संहितशफलक्षणवामादेश्च संज्ञायां शार्ङ्गरवाद्ययोगीन् यङश्चाप् ततः अन्ते यूनस्तिः इति सूत्रार्थविचारश्च सम्पन्नः। तावता स्त्रीप्रत्ययप्रकरणस्य अध्ययनं सम्पन्नम्। सम्प्रति अस्मिन् पाठे समासशब्दव्युत्पत्तिः, तस्य द्वैविध्यं, समर्थः पदविधिः इति सूत्रे विधिरिति शब्दः कर्मसाधनः, वृत्तेः पञ्चविधत्वं, कृत् तद्धितसमासैकशेषसनाद्यन्तधातुवृत्तयः इति पञ्चविधत्वं, समर्थशब्दार्थः कः इति निरूपणं, समर्थशब्दस्य अन्वर्थत्वं, समर्थसूत्रस्य परिभाषात्वं, व्यपेक्षा एकार्थीभावः इति भेदेन सामर्थ्यस्य द्वैविध्यं, भाष्यप्रामाण्येन जहत्स्वार्थापक्षः अजहत्स्वार्थापक्षः इति पक्षद्वयस्य निरूपणम् एवमाद्याः अंशाः निरूपयिष्यन्ते। अत्र आदौ किञ्चित् वक्तव्यमस्ति। अस्मिन् पत्रे अव्ययीभावसमासप्रकरणं वर्तते। नाम समासप्रकरणे प्रथमसमासप्रकरणत्वेन सह गण्यते। समासस्वरूपं कदा ज्ञायते इत्युक्ते वृत्तिस्वरूपं सुष्ठु ज्ञायते चेत् समासः एतादृशः भवति इति। नाम सामर्थ्यं नाम किम् इति आदौ ज्ञायते चेत् तदनन्तरं समासविषये प्रवृत्तिः भवति। तद्रीत्या समासे इत्युक्ते समासप्रकरणे कदा प्रवेशः भवितुमर्हति छात्राणाम् इत्युक्ते सामर्थ्ये सत्येव। यदा तत्र सामर्थ्यं तदानीमेव समासप्रकरणे छात्राणां प्रवेशः भवितुमर्हति। अतः अस्मिन् प्रकरणे समाससम्बद्धसामर्थ्यविषये उपोद्घातरूपेण किञ्चित् उच्यते। आदौ समासः कथमयं शब्दः निष्पन्नः चेत् सम् उपसर्गपूर्वकात् असुक्षेपणे इत्यस्मात् धातोः भावार्थे घञ् प्रत्यये कृते हलश्च इति सूत्रेण समासः नाम संक्षेपः इत्यर्थः। लोके समासो नाम संक्षेपः। यथा भगवद्गीतायां स च यो यत्प्रभावश्च तत्समासेन मे शृणु एतत् क्षेत्रं समासेन सविकारमुदाहृतं
समासेनैव कौन्तेय निष्ठा ज्ञानस्य या परा इत्येवं संक्षेपः इत्यस्मिन् अर्थे समासः इति शब्दः तत्र प्रयुक्तः। व्याकरणशास्त्ररीत्या तु समासः द्विविधः भवति स्थूलतः आदौ। कथम् इत्युक्ते विशेषसंज्ञाविनिर्मुक्तः समासः, विशेषसंज्ञायुक्तः समासः इति। तत्र विशेषसंज्ञाविनिर्मुक्तः समासः इत्युक्ते सुप्सुपा इत्यनेन विधीयमानः समासः, यथा भूतपूर्वः। अतः भूतपूर्वः इत्यत्र कः समासः इत्युक्ते तत्र विशेषसंज्ञा कापि नास्ति, सुप्सुपा इति समासः इति वदन्ति। अन्यः समासः भवति विशेषसंज्ञायुक्तः। कथम्? अयम् अव्ययीभावसमासः, अयं तत्पुरुषः, अयं बहुव्रीहिः, अयं द्वन्द्वः इत्यादि रीत्या विशेषसंज्ञायुक्तः चतुर्विधः भवति। अनया रीत्या तत्र समासस्य द्वैविध्यमुक्तं, विशेषसंज्ञा विनिर्मुक्तः, विशेषसंज्ञायुक्तः। एवं स्थिते समर्थः पदविधिः इति समासप्रकरणस्य मूलं सूत्रं भवति। तत्र पदविधिः इति पदे विधिशब्दः श्रूयते। विधीयते असौ इति विधिः। वि इत्युपसर्गपूर्वकात् दुधाय धारणपोषण इत्यस्मात् धातोः उपसर्गे किः इति सूत्रेण कि प्रत्यये कृते वि धा कि ककारस्य मध्यलोपे वि धा इ आतोर्विसूत्र आकारस्य लोपे विध इ विधिः इति। नाम विधीयते असौ इति विधिः। पदानां विधिः पदविधिः इति शेषषष्ठ्यन्तेन समासः। नाम पदानां सतां तदुद्देश्येन यो विधिः कुर्तद्धितादिः सः पदविधिः। कुर्तद्धितादिः इत्युक्ते कुर्तु तद्धित समास एकशेष इत्यादि। एवं स्थिते समासस्य पदोद्देश्यत्वं सुस्पष्टं ज्ञायते। कथम् इत्युक्ते राजन्नस् पुरुषासु इति स्थिते। नाम राजन्नस् इति षष्ठ्यन्तं पदं, पुरुषासु इति षष्ठ्यन्तं पदः, अतः पदोद्देश्येन तत्र समासः विधीयते। एवं यूपदारु, यूपायदारु, यूपाङे दारुसु पदद्वयम् उद्दिश्य तत्र समासः विधीयते इति समासस्य पदोद्देश्यत्वं समासप्रकरणे स्पष्टं ज्ञायते। एवं स्थिते कृदन्तप्रकरणे कथम् अत्र पदोद्देश्यत्वम् इति चेत् तत्र तत्रोपदं सप्तमी स्थम् इति सूत्रम्। उपपदम् इति महासंज्ञा कृता। अनया महासंज्ञया कर्मण्यन् इत्यादिभिः सूत्रैः ये कृत्प्रत्ययाः विहिताः तेषां कृदन्तानां विषयेपि तत्र पदोद्देश्यत्वं वर्तते। एतद्विषये अग्रे बहु विवरिष्यते। तत्सहचरितत्वेन नाम उपपदसहचरितत्वेन निरुपपदे नुल् तृचौ इति नुलादीनामपि तत्र पदोद्देश्यत्वं सिद्ध्यति। कर्मण्यन् इत्युक्ते कर्मवाचके सुबन्ते उपपदे अण् कुम्भं करोति इति कुम्भकारः। पदोद्देश्यत्वं तत्र वक्तुं शक्यते उपपदे इति महासंज्ञया। तर्हि करोति इति कर्ता, करोति इति कारकः, पचति इति पाचकः, पचति इति पक्ता नुल् तृचौ। अत्र साक्षात् पच धातोः उक्तः नुल् वा तृज् वा। तत्र कथमित्युक्ते तत्र महासंज्ञा उपपदमिति तत्सहचरितत्वे निरुपपदे यत्र उपपदं किमपि नास्ति तत्रापि तत्साहचर्यात् नुलादीनामपि तत्र पदोद्देश्यत्वं सिद्ध्यति। एवं स्थिते तद्धितान्तानां कथम् इत्युक्ते सार्थकतद्धितानां तस्यापत्यम् इत्यादिभिः सूत्रैः विहितानां पदवित्वं स्पष्टमेव। यथा दाशरथी इति वर्तते। कथमत्र अतैः सूत्रणैः प्रत्ययः इत्युक्ते तस्यापत्यम् इत्यधिकारसूत्रं वर्तते। षष्ठ्यन्तात् अपत्यमित्यर्थे वक्ष्यमाणाः अणादयः प्रत्ययाः भविष्यन्ति इति। इदानीं दशरथा ङस् इति सुबन्तं तत् उद्दिश्य इ प्रत्ययः विधीयते। एवं अतः एवं सार्थकतद्धिताः ये ये सन्ति नाम अपत्यार्थे वा समूहार्थे वा देवतार्थे वा इत्यामर्थेषु तत्र तेषां पदवित्वं स्पष्टमेव। अनन्तरं द्वन्द्व अपवादतया विहितः
स्वरूपाणामित्येकशेषोऽपि तत्र पदोद्देशकविधिरेव। कथमित्युक्ते चार्थे द्वन्द्वः इति सूत्रं, द्वन्द्वापवादोऽयम् एकशेषः इति। द्वन्द्वः कदा भवति इत्युक्ते सुबन्तानां, चार्थे द्वन्द्वः, चार्थे विद्यमानां सुबन्तानां द्वन्द्वः तत्र भवति, रामश्च लक्ष्मणश्च इति। तत्र द्वन्द्व अपवादः एकशेषः इत्युक्तं तेन तत्स अपवादत्वात् अयम् एकशेषोऽपि पदविधिरेव। एवं क्यच् वर्तते। कथमित्युक्ते सुप आत्मनः क्यच्, सुबन्तात् आत्मनः इच्छति इत्यस्मिन् अर्थे क्यच् प्रत्ययः इत्युक्तम्। एतत् सुबन्तं तत्र उद्दिश्य क्यच् प्रत्ययः विधीयते। सुबन्तं तत्र तत् साहचर्यात् सुबन्धत्वाभावेपि साक्षात् धातोः सनादयः विधीयन्ते, तेषां पदत्वं सिद्ध्यति। अनया रीत्या समासस्य, कृदन्तस्य, तद्धितान्तस्य, एकशेषस्य एवं सनाद्यन्तधातूनां सनादीनाञ्च तत्र पदोद्देश्यविधित्वं सिद्ध्यति इति एतावता स्पष्टता जाता। एवं स्थिते समर्थः नाम कः इति चेत् शक्तः इत्यर्थः। स्वकार्यनिर्वहणक्षमः लोके। अयं देवदत्तः महान् समर्थः वर्तते इत्युक्ते स्वकार्यनिर्वहणक्षमः। यद्यत् कार्यं भवति तस्य कार्यस्य निर्वहणे योग्यः क्षमः भवति चेत् समर्थः इत्युच्यते। स्वार्थप्रतिपादनमेव शब्दानां स्वकार्यं। तद्रीत्या व्याकरणशास्त्रे स्वकार्यं नाम किमित्युक्ते तत्तच्छब्दस्य यो अर्थः तदर्थप्रतिपादनमेव कार्यं तद्भवति शब्दानां कार्यं। नाम तत्तच्छब्दानां यः शब्दः स्वीक्रियते तस्य यो अर्थः तदर्थप्रतिपादने अत्र स्वकार्यं भवति। विग्रहार्थाभिधाने यः क्षमः समासादिः सः अर्थः अत्र समर्थः। यथा राज्ञः पुरुषः इति विग्रहवाक्यम्। इदानीं विग्रहार्थाभिधाने यः क्षमः राजन्नस् इति विग्रहवाक्यं, तदर्थविधाने कः क्षमः भवति? राजपुरुषः इति समासः। अतः सः तत्र समर्थः भवति। एवं रामश्च लक्ष्मणश्च रामलक्ष्मणौ इति विग्रहवाक्यं, तदर्थाभिधाने यः क्षमः इत्युक्ते रामलक्ष्मणौ इति द्वन्द्वसमासः, सः अत्र समर्थो भवति। अथवा समर्थपद आश्रयत्वात् लक्षणया समर्थः। एतावत् किं जातं? समर्थः इत्युक्ते समर्थस्य आश्रयः समर्थः। नाम समर्थानि पदानि आश्रयः यः भवति तत्र समर्थः। संगतः अर्थः समर्थः। समर्थ इत्यत्र सम् अर्थ, सम् इत्युक्ते संगतः अर्थः समर्थः। प्रादेव गताद्यर्थे प्रथमया इति वार्तिकेन प्रादिसमासः। संगतः नाम एकीभूतः इत्यर्थः। यथा संगतं घृतं एकीभूतार्थबोधशब्दाश्रितः, नाम एकोपस्थिति विषयत्वं। संगतं घृतम् इत्युक्ते एकीभूतम् इत्यर्थः। तद्वत् अत्रापि तत्र समर्थ इत्युक्ते एकोपस्थिति विषयत्वं। नाम यथा राजपुरुष इति वर्तते, एतदर्थं वाक्यं भवति विग्रहवाक्यं राज्ञः पुरुषः इति। वस्तुतः राज्ञः इति पृथक् पदं, पुरुष इति पृथक् पदं, किन्तु राजपुरुष इति पदं किं करोति? एकीभूतः यः अर्थबोधः तत्र बोध्यते, तदर्थाभिधाने शक्तः राजपुरुष इति समासः। ततोपि तदर्थप्रतीतिः। नाम यथा राज्ञः पुरुषः इत्युक्ते विग्रहेण यः अर्थः प्रतीयते स एव अर्थः समासेनापि विधीयते, तदेव अत्र सामर्थ्यं नाम। एवं स्थिते अयं समर्थः पदविधिः इति विधिः अधिकारत्वेन स्वीक्रियते। अस्य अधिकारत्वं वा परिभाषात्वं वा यदि अधिकारत्वेन स्वीक्रियते तर्हि स्वरितेनाधिकारः इति नियमः। स्वरितगुणयुक्तं समर्थपदम् अधिक्रियमाणस्य वक्तव्यं। नाम समर्थः पदविः इति सूत्रे समर्थपदं कीदृशं भवेत् इत्युक्ते स्वरितस्वरयुक्तम् इति वक्तव्यं। किञ्च योगे योगे उपतिष्ठते प्रतियोगम् उपस्थितिः। नाम जागृते श्रीतां सम्प्रति विचारः अस्ति, समर्थः पदविधिः इति सूत्रं किं परिभाषासूत्रम् उत अधिकारसूत्रम्। यदि अधिकारसूत्रम् इत्युच्यते तर्हि अत्र स्वरितस्वरः वक्तव्यः। किञ्च
प्रतियोगम उपस्थितिः ततः परं यानि यानि सूत्राणि सन्ति सर्वत्रापि समर्थः पदविधिः समर्थः पदविधिः समर्थः पदविधिः इत्येवं रीत्या योगे योगे उपस्थितिः किञ्च उत्तरेषां पदविधित्व अव्यभिचारात् पदविधिरिति आवश्यकं यतोहि उत्तराणि सूत्राणि यानि सन्ति तेषां पदवित्वम् अस्त्येव इति हेतोः पदविधिः इति पदम् अनावश्यकं स्यात् कदा अस्य अधिकारत्वे एतावता त्रयः अंशाः आगताः नाम अयम् अधिकारः इत्युच्यते चेत् आदौ स्वरितस्वरः वक्तव्यः योगे योगे उपस्थितिः द्वितीयः दोषः तृतीयः दोषः इत्युक्ते उत्तरेषां सूत्राणां पदविधित्वम् अव्यभिचरितम् इति हेतोः पुनः तत्र पदविधिः इति पदम् अनावश्यकम् अतः पदविधिग्रहणात् नायम् अधिकारः किन्तु परिभाषैव इति किन्तु प्रकरणान्तर्व्यवहिते कृदादिषु नेदम् उपतिष्ठते किञ्च एतत् सूत्र प्राग्वर्ति एकशेष प्रकरणस्य असंग्रहापत्तिः यदि अधिकार सूत्रम् इत्युच्यते चेत् अस्मात् सूत्र नाम एकशेष प्रकरणस्य एतत् सूत्र प्राग्वर्ति एकशेष प्रकरणस्य जाग्रते श्रूयतां समर्थ पदविधि सूत्रात् प्रागेव एकशेष प्रकरणं वर्तते यतो अधिकार सूत्रम् इत्युच्यते चेत् उत्तरसूत्रेषु अर्थबोधजनकत्वं पूर्वसूत्रेषु न स्यात् अतः अयम् अधिकारः न भवति किन्तु परिभाषैव किञ्च अयम् अधिकारः इत्युच्यते चेत् समासे अङ्गुले सङ्गः इति सूत्रं शतविधायकं सूत्रमिदम् ओत्वोष्ठयोः समासेव इति पररूपविधायकम् अत्रापि यदि अधिकारः स्यात् चेत् समासे अङ्गुले सङ्ग इति सूत्रे समासग्रहणं व्यर्थं स्यात् ओत्वोष्ठयोः समासेव इति वार्तिके समासग्रहणं व्यर्थं स्यात् अतः तत्र उभयत्रापि नाम समासेऽङ्गुले सङ्गः इति सूत्रे ओत्वोष्ठयोः समासे इति वार्तिके च समासपदग्रहणसामर्थ्यात् नायम् अधिकारः किन्तु परिभाषैव इति सुष्ठु बोध्यते एवं स्थिते सामर्थ्यं यत्र समर्थः पूर्वमुक्तं नाम सामर्थ्याश्रितः इति स्वार्थपर्यवसायिनाम् आकाङ्क्षादि वशात् यः परस्परं सम्बन्धः सा व्यपेक्षा सामर्थ्यं द्विधम् इत्युक्तम् एकार्थी भावरूपं सामर्थ्यं व्यपेक्षारूपं सामर्थ्यम् एतावत् पर्यन्तम् एकार्थी भावविषये उक्तम् इदानीं व्यपेक्षा नाम स्वार्थपर्यवसायिनाम् आकाङ्क्षादिवशात् यः परस्परसम्बन्धः सा व्यपेक्षा सा च राज्ञः पुरुष इति वाक्ये वर्तते राज्ञः किं पुरुषः तदानीं तत्र आकाङ्क्षा शान्ता पुरुषः इत्युच्यते कोऽयं पुरुषः इत्युक्ते राज्ञः पुरुषः कस्यायं पुरुषः कोऽयं पुरुषः इत्येवम् अतः स्वार्थपर्यवसायिनाम् आकाङ्क्षादिवशात् यः परस्परं सम्बन्धः सा व्यपेक्षा इति कुत्र भवति वाक्ये भवति तत्र अपेक्षायां सन्निहितः सर्वोऽपि अन्वेति यथा उदाहरणार्थं राज्ञः पुरुषः अश्वः भार्या इत्यादि राज्ञः पुरुषः राज्ञः अश्वः राज्ञः पत्नी इत्येवम् एवं राज्ञः देवदत्तस्य च पुरुषः अयं पुरुषः राज्ञः अपि भवति देवदत्तस्य भवति इत्युक्ते सेवकः इत्यर्थः अत्र पुरुषो नाम एवं स्थिते एकार्थी भावः वृत्तावेव भवति नाम पंचसुवृत्तिष्वेव एकार्थी भावः भवति यथा राजपुरुष इत्यादिषु समास कुर्तु तद्धित समास एकशेष सनाद्यन धातुवृत्तिषु एकदेशे राज्ञी नाम राजपुरुष इत्यत्र पदद्वयं तत्र श्रूयते तत्र एकदेश राजशब्दः यः वर्तते राज्ञी वृद्धस्य इत्यादीनां विशेषणानां सम्बन्धः न भवति तत्र विग्रहे तु नाम वाक्ये तु अवश्यं भवति राज्ञः इत्युक्ते वृद्धस्य राज्ञः वृद्धस्य राज्ञः महतः राज्ञः इत्येवं रीत्या वाक्ये तु विशेषणानाम् अन्वयः भवति यदा समासः कृतः एकदेशे समासस्य एकदेशे विशेषणानाम् अन्वयः न भवति तर्हि देवदत्तस्य गुरुकुलम् इति वर्तते अत्र गुरुकुलम् इति समस्तपदं भवद्भिः किमुक्तम् एकदेशे विशेषणानाम् अन्वयः न भवति इति तर्हि गुरुकुलम् इत्युक्ते देवदत्तस्य यो गुरुः तस्य कुलम् इत्येव
तर्हि समासे एकदेशेऽपि विशेषणाम् अन्वयः अस्ति एव इति चेत् भोः देवदत्तस्य गुरुकुलमित्यादौ देवदत्तपदार्थस्य गुरौ नान्वयः, किन्तु गुरुकुलम् इति यः समुदायः वर्तते तत्रैव अन्वयः भवति, एकदेशे गुरौ नान्वयः। तर्हि गुरुसम्बन्धः कथं? देवदत्तस्य गुरुकुलम् इत्युक्ते कुलेन सम्बन्धः स्यात्, गुरुणा सम्बन्धः कथम् इत्युक्ते गुरुद्वारा सम्बन्धः भवति। तदेव तत्र उक्तं समुदायेन सम्बन्धो येषां गुरुकुलादिना इत्येवं रीत्या कारिकया तदुक्तं वर्तते। अत एव राजपुरुषः इत्युक्ते राजा भिन्न स्वामिक भेदवद् राजसम्बन्धवत् पुरुषोपस्थापकत्वम् एकार्थी भावः। एतावत् समर्थसूत्रे सामर्थ्यं कीदृशम् इत्युक्ते एकार्थी भावरूपं सामर्थ्यम्। एकार्थी भावसामर्थ्यम् इत्युक्ते सम्यक् श्रूयतां, राजपुरुषः इति वर्तते रूपमिदं। राजा भिन्नः यो स्वामी तत्स्वामिकः पुरुषः इति अनयोर्द्वयोः परस्परं सम्बन्धः भवति, स एव एकार्थी भावः। पृथक् अर्थः येषां पदानां तानि पृथक् अर्थानि तेषाम् इत्यर्थः। अर्थगतं पृथक्त्वं च भिन्नोपस्थितिविषयत्वरूपम्। एकार्थी भावः एकर्थत्वम् उच्यते अधः इति वचनं, वचपरिभाषण इत्यस्मात् धातोः कर्मणि ल्युट् प्रत्ययः भवति। एतावत् भिन्नोपस्थितिविषयार्थबोधकपदानां राज्ञः इत्युक्ते राजसम्बन्धः अर्थः, पुरुषः इत्युक्ते पुरुषः इत्यर्थः। इदानीम् एतावत् परस्परं भिन्ना उपस्थितिः अत्र वर्तते। भिन्नोपस्थितिविषयार्थबोधकानि यानि पदानि राज्ञः पुरुषः इत्यादीनि पदानि, एतेष अत्र पदद्वयमे स्वीकुर्मः प्रकृते। राज्ञः इति पदं, पुरुष इति पदम्, अनयोः पदयोः एकोपस्थितिजनकत्वम्। अयं पुरुषः राजस्वामिकः, अयं राजा पुरुषस्य स्वामी इत्येवम् एकोपस्थितिजनकत्वम् इति यद् वर्तते स एव एकार्थी भावः। एतादृशः एकार्थी भावः समर्थपदवाच्यः इत्यर्थः। पृथगर्थानां पदानाम् एकार्थी भावः समर्थवचनम् इति वार्तिकारणं वचनं। पृथगर्थानां पदानाम् इत्युक्ते वाक्ये पृथगर्थानां पदानाम् एकार्थी भाव, वृत्तौ एकार्थी भावः यः भवति स एव समर्थः। इदानीं समर्थः पदवीति सूत्रस्य सार्थक्यं। यदि इदं सूत्रं नास्ति चेत् जाग्रतया श्रूयतां, द्वितीयाश्रितातीत इत्यादिना सूत्रेण द्वितीया तत्पुरुषसमासः उक्तः, यथा कृष्णश्रितः, कृष्णं श्रितः, कृष्णश्रितः। कृष्णम् इति पदं द्वितीयान्तं, द्वितीया नाम द्वितीयाभक्त्यन्तं पदं श्रितादिभिः सह समस्यते, यथा कृष्णं श्रितः, कृष्णश्रितः। यदि समर्थपदिसूत्रं नास्ति तर्हि पश्य देवदत्त कृष्णं श्रितः विष्णुमित्रः गुरुकुलम् इत्यत्रापि अत्रापि कृष्णम् इति पदं श्रूयते, श्रित इति पदं श्रूयते इति हेतोः अत्रापि द्वितीया तत्पुरुषः स्यात्, किन्तु सामर्थ्यम् अत्र नास्ति। कुतः? भो देवदत्ता कृष्णं पश्य, तावता तत् भिन्नं वाक्यं। विष्णुमित्रः गुरुकुलं श्रितः इत्यत्र भिन्नं वाक्यम्। अतः परस्परम् अनयोः सम्बन्धः नास्ति इति हेतोः अत्र समासः न भवति। एवमेव तृतीया तत्कृतार्थेनुगडवचनेन शङ्कुलया खण्डः, शङ्कुला खण्डः इति। एवं स्थिते किं त्वं करिष्यसि शङ्कुलया? खण्डो देवदत्तः उत्पलेन इति। नाम शङ्कुलया त्वं किं करिष्यसि तद्वाक्यं समाप्तं। देवदत्तः उत्पलेन खण्डः, अत्र किं जातम् इत्युक्ते शङ्कुलाशब्दार्थस्य खण्डशब्दार्थस्य परस्परम् अन्वयः एव नास्ति इति हेतोः नात्र समासः। एवं चतुर्थी तदर्थार्थ बलहितसुखरिक्षतैः इति सूत्रेण चतुर्थी तत्पुरुष उक्तः, यथा यूपाय दारु, परस्परं सम्बन्धः तत्र वर्तते। गच्छ त्वं यूपाय, दारु देवदत्तस्य, त्वं यूपाय, यूपार्थं गच्छ इति एकं वाक्यं समाप्तं। देवदत्तस्य इदं दारु वर्तते, अतः अत्र यूपशब्दार्थस्य दारुशब्दार्थेन परस्परं सम्बन्धः नास्ति इति हेतोः अत्र समासो न भवति। एवं पंचमी भयेन वृकात् भयं, यद् भयं तद्वृकात्, यच्च भयं तद्वृकात्,
वृकात् किं भयम् इत्येवरीत्या परस्परम् अत्र उभयोः पदार्थयोः सम्बन्धः अस्ति इति समासः जातः। गच्छत्वं मा वृकेभ्यः भयं देवदत्तस्य यज्ञदत्ता तत्र किं जातं त्वं वृकेभ्यः मा गच्छ वाक्यं समाप्तं। देवदत्तस्य यज्ञदत्तात् भयम् एतावत् तत्र वृकशब्दार्थस्य भयशब्दार्थः परस्परं सम्बन्धो नास्ति इति हेतोः अत्र समासः न प्रवर्तते सामर्थ्याभावात्। एवं राज्ञः पुरुषः राजपुरुषः परस्परम् उभयोः सम्बन्धः वर्तते। षष्ठी तत्पुरुषः प्रवृत्तः। भार्या राज्ञः नाम राज्ञः भार्या देवदत्तस्य पुरुषः पुरुषो देवदत्तस्य अत्र तु परस्परं राजपदार्थस्य पुरुषपदार्थेन सम्बन्धो नास्ति इति हेतोः सामर्थ्याभावात् समासो न। एवं सप्तमी शौण्डैः इति सप्तमी तत्पुरुषसमासो भीतः यथा अक्षयेषु शौण्डः निष्णातः समर्थ इत्यर्थः। अत्र समासो भवति शक्तस्त्वम् अक्षयेषु इत्येकं वाक्यं। शौण्डः पिबति पानागारे पानागारे शौण्डः पिबति इत्यत्र तु न समासः कुतः इत्युक्ते सामर्थ्याभावात्। अतः यदि समर्थः पदः इति नास्ति चेत् अत्र सर्वत्रापि यथा कृष्णश्रितः इत्यत्र समासः पश्य देवदत्तकृष्णं श्रितो विष्णुमित्रो गुरुकुलम् इत्यादिषु सर्वत्रापि अनभीष्टेऽपि स्थले तत्र समासः प्राप्नुयात् तन्निवारणार्थम् इदं सूत्रम् आवश्यकम्। एवं स्थिते केवलं समर्थो विधिः तावदेव सूत्रमुच्यते चेत् को दोषः? पदग्रहणाभावे समर्थो विधिः सूत्रं तर्हि वर्णविधावपि इदं सूत्रं प्रवर्तेत। यथा तिष्ठतु दध्याशन त्वं शाकेन अत्र तिष्ठतु दधि अशानत्वं शाकेन अत्र यणादेशः इष्टः किन्तु वर्णकार्यमिदं दध्यासन इत्यत्र दधि अशान भुङ्क्ष्व इत्यर्थः। अत्र एकोडिसु यणादेशः इष्टः यणादेशः वर्णकार्यम् अतः वर्णकार्येऽपि समर्थपरिभाषा प्रवर्तते चेत् अत्र सामर्थ्याभावेन तत्र यणादेशः न स्यात्। अतः अत्र वर्णनिमित्तके कार्ये अस्य अप्रवृत्त्यर्थं पदग्रहणम् आवश्यकं। तदेव तदिशब्दार्थस्य दशशब्दार्थे एकार्थी भाव अभावात् तद् यणादेशो न स्यात्। एवं तिष्ठतु कुमारी छत्रं हर देवदत्तादिति नाम कुमारी छत्र इति स्थिते दीर्घात् इति सूत्रेण तुगागमः इष्टः। कुमारी छत्रम् अत्र तुगागमे कृते दीर्घात् इति सूत्रेण तुगागमे कृते स्थिति स्तोष्टनासु स्थिति कुमारी छत्रमिति न वर्णनिमित्तकं कार्यमिदम् अत्रापि अयं तुगागमः न स्यात्। कदा पद इति शब्दस्य अभावे समर्थो विधि यत्र सामर्थ्यं तत्र विधिः इत्युक्ते यत्किञ्चिदपि कार्यं प्रवर्तते कुत्र इत्युक्ते वर्णविधावपि स्यात् इति अयं दोषः। पदान्तवादि तुगागमः भवेत् किल इत्युक्ते सत्यं भोः दीर्घात् सूत्रेण तुग् मास्तु कुत्र कुमारी छत्रम् इत्यत्र पदान्ताद्वैत अन्यसूत्रं वर्तते किल इत्युक्ते तेन सूत्रेण इतः तुगागमस्तु वैकल्पिकः इति हेतोः विकल्पतया स्यात् तत् न इष्टं नित्यतया इष्टमिति हेतोः तत्सिद्ध्यर्थमत्र समर्थः पदी सूत्रे पदग्रहणम् आवश्यकम्। पदग्रहण अभावे एते दोषः आयान्ति। एवं स्थिते कृत् तद्धित समास एकशेषणाद्यन्त धातुवृत्तैः पञ्चवृत्तयः इत्युक्तम्। आदौ वृत्तिर्नाम किम्? अयमेव प्रश्नः भाष्येऽपि कृतः। अथ ये वृत्तिं वर्तयन्ति किं ते आहुः? वृत्तिर्नाम किम्? चेत् समाधानमुक्तं परार्थाभिधानं वृत्तिर्त्याहुः इति। परशब्दः तदर्थपरः परार्थाभिधानम् इत्यत्र यद्यपि अर्थशब्दः श्रूयते सः तिष्ठतु परः इति शब्दस्यैव अर्थः भवति परार्थ इति न एतावत् किं जातं परार्थाभिधानं वृत्तिः इति। परेण इत्युक्ते परार्थेन युक्तः अर्थः परार्थः इति मध्यमपदलोपि समासः अत्र भवति। परस्य अर्थेन सम्बद्धः यः स्वार्थः तस्य अभिधायिभिः या उपस्थितिः तत्करणम्। अभिधानशब्दः करणे ल्युडन्तः अत्र अभिधीयते अनेन इति अभिधानम् इति। एवं स्थिते इयं वृत्तिः परार्थाभिधानं वृत्तिः तदुक्तम्। इयं वृत्तिः द्वेधा कथमित्युक्ते जहत्स्वार्था जहत्स्वार्थे द्वे वृत्ति ते पुनस्त्रिधा इति। जहत् स्वं पदं यं सः
जहत्स्वः सः अर्थः यस्याः सा जहत्स्वार्था एवं न जहत् स्वं पदं यं सः अजहत्स्वः सः अर्थः यस्याः अजहत्स्वार्था इत्येवं तत्र वृत्तिः जहत्स्वार्था वृत्तिः अजहत्स्वार्था वृत्तिः द्विधा भवति इत्युक्तम्। एवं स्थिते का पुनर्वृत्तिर्न्याय्या भोः अत्र समासादिप्रकरणेषु का वृत्तिः न्याय्या यतोहि भवता वृत्तिद्वयमुक्तम् इति चेत् समाधानमुक्तं जहत्स्वार्था इति युक्तं पुनः जहत्स्वार्था नाम वृत्तिः स्यात् जहत्स्वार्था वृत्ति नाम स्वार्थस्य त्यागः इत्येवं कुत्रापि भवति वा अत्र कैटः याचष्टे उपात्तस्य अर्थस्य त्यागाभावात् यतोहि जहत्स्वार्थे इत्युक्ते स्वार्थस्य त्यागः नाम पदं श्रूयते शब्दः श्रूयते तस्य अर्थः नास्ति त्यागः तत् कथं यथा अग्निना इव औष्ण्यस्य इति अग्निः इत्युक्ते औष्ण्यम् अवश्यं भवत्येव तद्रीत्या पदमित्युक्ते अर्थः भवत्येव किन्तु अर्थस्य त्यागः इति कथम् इति चेत् बाढं युक्तं नाम अर्थस्य त्यागः भवत्येव एवं हि दृश्यते लोके पुरुषोऽयं परकर्मणि प्रवर्तमानः स्वं कर्म जहाति तक्षा राजकर्मणि प्रवर्तमानः स्वं तक्षकर्म जहाति एवं युक्तं यद्राजा पुरुषार्थे वर्तमानः स्वम् अर्थं जह्यात् उपगुश्च अपत्यार्थे वर्तमानः स्वमर्थं जह्यात् इति नाम एकः पुरुषः वर्तते अन्यस्य पुरुषस्य कर्मणि सः प्रवृत्तः तदानीं स्वं कर्म जहाति नाम स्वीयं यत्कर्म तज्जहाति यथा दृष्टान्तः तक्षा वर्धकः राजकर्मणि प्रवर्तमानः नाम प्रभोः कार्यं वर्तते तत्र प्रवर्तमानः स्वं कर्म स्वीयं तक्षकर्म जहाति एवं राजा पुरुषार्थे वर्तमानः स्वम् अर्थं जह्यात् एवं उपगुश्च अर्थे वर्तमानः स्वमर्थं जह्यात् तत्र कैयटः यदा राज्ञा तक्षा दौत्यादौ नियुज्यते अत्र अन्योऽपि अर्थः कैयटेन प्रदर्शितः कश्चन तक्षा वर्तते राजा तमाहूय तक्षकर्मणि न तं प्रवर्तयति किन्तु किमपि दौत्यं कर्म वर्तते तत्र नियुज्यते तदयने अयं किं करोति स्वीयं यत् तक्षकर्म तज्जहाति अतः कर्मत्यागः स्वीयं यत् कर्म यथा त्यज्यते तद्वत् स्वीयः अर्थः त्यज्यते इति प्रदीप नाम कैयटेन उक्तम् एवं स्थिते ननु चोक्तं राजपुरुषमानय इत्युक्ते पुरुषमात्रस्य आनयनं प्राप्नोति औपगौमानय इत्युक्ते अपत्यमात्रस्य इति भोः भवता एव उक्तं किमिति राजपुरुषमानय इत्युक्ते पुरुषमात्रस्य आनयनं प्राप्नोति औपगौमानय इत्युक्ते अपत्यमात्रस्य प्राप्नोति इत्युक्तं किल चेत् नैष दोषः जहदप्यसौ स्वार्थं न अत्यन्ताय जहाति यद्यपि स्वार्थं जहाति किन्तु सर्वात्मना स्वार्थं न जहाति कथम् इत्युक्ते यः परार्थविरोधी स्वार्थः तं जहाति परार्थविरोधी स्वार्थः तं जहाति तद्यथा राजकर्मणि प्रवर्तमानः स्वं तक्षकर्म जहाति न तु तक्षायः वर्तते वर्धकः स्वीयं हिक्कित हसित कण्डूयितादिकं यद्वर्तते तत्तु कर्म न जहाति अतः जहदप्यसौ स्वार्थं न अत्यन्ताय जहाति न च अयमर्थः परार्थविरोधी विशेषणं नाम तस्मात् न हास्यति हास्यति इत्युक्ते ओहाक्त्याग इत्यस्य धातोः लृट् लकारे रूपं सर्वथा स्वार्थत्यागे परोपकार असंपादनम् अनुपादानमेव तस्य स्यात् कथम् इत्युक्ते नाम परोपकार असंपादनात् क्षन्तव्यं परोपकार असंपादनात् अनुपादानमेव तस्य स्यात् अतः कैयटः एनां पंक्तिमित्थं याचष्टे हिक्कितादीनां प्राणिधर्मत्वात् स्वीयं कर्म तत्तु हातुं न शक्यते हिक्कितं हसितं कण्डुयितं तस्य त्यागः क्रियते चेत्
राजकर्म विच्छिद्ये यथा श्वासः वर्तते श्वासः स्वेन स्वीकर्तव्यः स्वीयं तत् कर्म भवति नाम राज्ञः कर्मण्यहं प्रवृत्तः अस्मि अतः स्वीयं कर्म त्याज्यमित्युक्ते अयं तु अवश्यं म्रियेत इति प्रदीपस्य आशयः अथवा अन्वयाद् विशेषणं भविष्यति यथा मल्लिकापुटश्चम्पकपुट इति निष्कीर्णास्वपि सुमनस्सु अन्वयाद् विशेषणं भवति भाष्यकाराणाम् एताः पंक्तयः अथवा अन्वयाद् विशेषणं भविष्यति तद्यथा मल्लिकापुटः चम्पकपुटः इति निष्कीर्णास्वपि सुमनस्सु अन्वयाद् विशेषणं भवति मल्लिकापुटः इति पात्रविशेषः चम्पकपुटः इति पात्रविशेषः तस्मात् पात्रात् तस्मात् पुटात् मल्लिका पुष्पाणां पार्श्वे स्थापनं जातम् एवं चम्पकपुष्पाणां पार्श्वे स्थापनं जातम् अथापि सः गन्धः यः भवति निष्कीर्णास्वपि सुमनस्सु गन्धः भवत्येव इति यथा अत्र नागेशो वदति पुष्पाणाम् उद्योते पुष्पाणाम् अभावेपि गन्धान्वयमात्रेण पूर्वतनीं पुष्पसत्ताम् अनुमाय अयं मल्लिकापुटः अयं चम्पकपुटः इत्यादिर्व्यवहारः तथा वृत्तौ राजपदस्यार्थ अभावेपि राजपदं श्रूयते तदर्थ अभावेपि वाक्यदृष्टसार्थक राजशब्दानुपूर्वी सत्वमात्रेण राज्ञः पुरुषेति विग्रहवाक्यम् अतः राजपदस्य अर्थाभावि वाक्ये दृष्टं यत् वाक्यदृष्टसार्थक राजशब्दानुपूर्वी सत्वमात्रेण वाक्ये यथा राजसंबन्धवतः पुरुषस्य प्रतीतिः तथा वृत्तावपि राजसंबन्धतः पुरुषस्यैव पुरुषपदात् प्रतीतिरित्यर्थः इति उद्योतकारः अथवा समर्थाधिकारोऽयं वृत्तौ क्रियते सामर्थ्यं नाम भेदः संसर्गो वा अपर आह भेद संसर्गौ सामर्थ्यम् इति कः पुनः भेदः संसर्गो वा इह राज्ञ इत्युक्ते सर्वं स्वं प्रसक्तं पुरुष इत्युक्ते सर्वः स्वामी प्रसक्तः इह इदानीं राजपुरुषमाने इत्युक्ते राजा पुरुषं निवर्तयत्यन्येभ्यः स्वामिभ्यः पुरुषोऽपि राजानम् अन्येभ्यः स्वेभ्यः एवं एतस्मिन् उभयतो व्यवच्छिन्ने यदि स्वार्थं जहाति कामं जहातु न जाति चेत् पुरुषमात्रसानैनं भविष्यति इति स्पष्टं भगवता भाष्यकृता उक्तम् एतावता जहत्स्वार्थावृत्तिम् आश्रित्य एकार्थी भावः निरूपितः वृत्तिर्द्विविधा इत्युक्तं जहस्वार्था अजहस्वार्थ इति तत्र जहस्वार्थायां वृत्तौ समासादिकार्यं कथं भवति इति एतावता निरूपितं सम्प्रति अजहत्स्वार्था पक्षः विचारयिष्यते अथवा पुनः अजहत्स्वार्था वृत्तिः युक्तं पुनः इदं यत् अजहत्स्वार्था नाम वृत्तिः स्यात् इति अत्र पुनः कैयटः स्वार्थम् अजहतः वशीकृतस्य अर्थान्तरोपादानम् अयुक्तम् इति स्वार्थं न जहाति वशीकृतस्य अर्थान्तरेण उपादानम् इदं कथम् इति चेत् भाष्यकारैः समाधानम् उक्तं बाढं युक्तम् एवं हि दृश्यते लोके भिक्षुकोऽयं द्वितीयां भिक्षां समासाद्य पौरान्न जहाति सञ्चयाय एव प्रवर्तते इति नाम जहस्वार्थावृत्तावपि भगवता भाष्यकृता दृष्टान्तः प्रदर्शितः अजहस्वार्थावृत्तावपि लौकिकदृष्टान्तः प्रदर्शयिष्यते नाम भाष्यकारस्तु सर्वत्र समर्थः अत्र अजहस्वार्थावृत्तौ दृष्टान्तः दीयते भिक्षुकोऽयं लोके कुत्रचित् गृहं गत्वा भिक्षां सम्पादयति द्वितीयं गृहं गत्वा तत्रापि द्वितीयां भिक्षां सम्पादयति द्वितीया भिक्षा लब्धा इति विचिन्त्य पूर्वां भिक्षां न जहाति सञ्चयाय एव प्रवर्तते न केवलं प्रथमं गृहं द्वितीयं गृहमेव यावन्ति गृहाणि तत्र अपेक्षितानि भवन्ति सर्वाणि गृहाणि सः गच्छति सञ्चयाय एव प्रवर्तते इति अतः अत्रापि एवमेव राजनिष्ठविशेष्यतायाः अत्यागेपि पुरुषनिष्ठविशेष्यतानिरूपितविशेषणतायाः
राजपदार्थस्वीकार एव सञ्चयः। प्रकृते सञ्चयो नाम लौकिकदृष्टान्ते तु सञ्चयः सुष्ठु ज्ञातः भिक्षुकदृष्टान्तेन। प्रकृते राजपुरुष इत्यत्र कथं सञ्चयः इति चेत् राजनिष्ठविशेष्यतायाः अत्यागेऽपि पुरुषनिष्ठविशेष्यता निरूपित विशेषणतायाः राजपदार्थस्वीकारेव सञ्चयः। नाम राजसम्बन्धी अयं सेवकः। अतः अस्मिन् पक्षे जहदप्यसौ नात्यन्ताया इति पक्षे परार्थाभिधानमित्यस्य परार्थान्वितस्वार्थाभिधानमित्यर्थः इति उद्योतकारः नागेशः अभिप्रैति। अजहस्वार्थे शङ्का कृता। भोः ननु उभयोर्विद्यमानस्वार्थयोः द्वयोः द्विवचनम् इति द्विवचनं प्राप्नोति। नाम अजहत्स्वार्थः तस्य नाम एव। नाम राजपदार्थस्यापि त्यागः नास्ति, पुरुषपदार्थस्यापि त्यागः नास्ति इत्युक्ते उभौ अर्थौ तत्र प्रतीयेते। उभौ अर्थौ यथा प्रतीयेते द्वित्वे द्विवचनम् इति द्विवचनं प्राप्नोति। ननु उभयोः विद्यमानस्वार्थयोः द्वयोः द्विवचनमिति द्वेकयोर्द्विवचनेकवचनं द्विवचनं प्राप्नोति इति प्रश्नः। तदानीं प्रश्नः कृतः, भोः कस्याः पुनः द्विवचनं प्राप्नोति इति चेत् प्रथमायाः इति चेत् न प्रथमा समर्थो राजा भवतु षष्ठ्या स्तरे नाम राजपुरुष इत्यत्र प्रथमायाः द्विवचनं प्राप्नोति। न प्रथमा समर्थो राजा भवतु तर्हि षष्ठ्या स्तरे प्राप्नोति नाम षष्ठी विभक्तेः द्विवचनं प्राप्नोति चेत् न षष्ठी समर्थः पुरुषः प्रथमायाः तर्हि प्रथमा समर्थो राजा तत्र न भवतु षष्ठ्या स्तरे प्राप्नोति न षष्ठी समर्थः पुरुषः किन्तु प्रथमा एव तर्हि प्राप्नोति। तर्हि ननु चोक्तं न प्रथमा समर्थो राजा इति चेत् अत्र जावृते श्रूयताम्। अभिहितस्सोऽर्थोऽन्तर्भूतः प्रातिपदिकार्थः सम्पन्नः तत्र प्रातिपदिकार्थे प्रथमेति प्रथमायाः एव द्विवचनं प्राप्नोति। अभिहितस्सोऽर्थः अन्तर्भूतः प्रातिपदिकार्थः सम्पन्नः तत्र प्रातिपदिकार्थे प्रथमा इति प्रथमायाः एव द्विवचनं प्राप्नोति। विवरणं दीयते। कश्चित् अर्थः अभिहितोऽपि न अंतर्भूतः। कैयटस्य व्याख्यानमिदं। कश्चित् अर्थः अभिहितोऽपि पदेन न तत्र अंतर्भूतः। यथा राज्ञः इति षष्ठ्या सम्बन्धः अभिहितः न कुत्रचित् अंतर्भावं यातः। कश्चित् अंतर्भूतोऽपि नाभिहितः। यथा राजसखः इति वर्तते। तत्पुरुषे राजा सखा अस्य इत्यर्थोऽपि तत्र अंतर्भवति। बहुव्रीहिरपि तत्र अंतर्भवति किन्तु नाभिहितः न त्वभिधीयते। तथा कश्चित् अर्थः अभिहितः अंतर्भूतः। यथा पचति इति कर्ता अभिधीयमानः गुणभावात् अंतर्भूतः। नाम पचति इति वर्तते। पचति इति अत्र अंशद्वयं पच् इति धातुः तिङ् प्रत्ययः कर्ता अभिधीयते किन्तु सः तत्र गौणः कुतः इत्युक्ते धात्वर्थव्यापारमुख्यविशेष्यः एव तत्र प्रधानतया भवति इति हेतोः धात्वर्थ एव तत्र प्रधानः। नाम कर्ता तिङा अभिधीयमानोऽपि गुणभावात् तत्र अन्तर्भूतः न तु असौ प्रातिपदिकार्थे इति अनया रीत्या त्रयम् अत्र उपात्तं। तत्र सम्बन्धः अभिहितः अन्तर्भूतः प्रातिपदिकार्थः सम्पन्न इति हेतोः पुरुषशब्दोत्तरं या प्रथमा विभक्तिः तस्याः द्विवचनं प्राप्नोति इति कैयटेन तदाशयः प्रदर्शितः। एवं स्थिते एषा शङ्का वारिता। कथम् इत्युक्ते सङ्घातस्य एकत्वमर्थः तेन अवयवगतः सुबुत्पत्तिर्न भविष्यति। संघातस्य एकत्वमर्थः तेन अवयवगतः सुबुत्पत्तिः न भविष्यति। संघातेन एकत्वम् उक्तं पुनः अवयवगता संख्यामादौ सुबुत्पत्तिः न भविष्यति। कैयटः वदति इह राजपुरुषशब्दात् संघातात् विभक्त्या उत्पत्तव्यं तेन च संघातेन अवयवार्थोपकृतः एकत्वसंख्यायुक्तः विशिष्टः अर्थः प्रतिपाद्यते इति तदाश्रयम् एकवचनं प्रवर्तते न तु गुणभूतावयव संख्याश्रयं द्विवचनं। समुदायात् सुप्रत्ययः यदा कृतः तत्र
एकत्वमेव तत्र विधीयते न तत्र तत्र गुणभूताय संख्याश्रयं द्विवचनं नैव भवति। अनया रीत्या जहत्स्वार्थायाम् अजहस्वार्थायां वा वृत्तौ आश्रयमाणायां राजपुरुष इत्यत्र समन्वयः भवत्येव इति पक्षद्वयेपि न कश्चित् दोषः इति स्थूलतः अर्थः सम्पन्नः। एतावता अस्मिन् पाठे समासशब्दस्य व्युत्पत्तिः, तद्भेदाः, पदविधित्वविचारः एवं समर्थशब्दार्थविचारः, अस्य सूत्रस्य परिभाषात्वमेव इति निरूपणम्, अधिकारत्वे दोषप्रदर्शनं, व्यपेक्षा एकार्थीभाव द्विविधं सामर्थ्यं, समासादौ एकार्थीभाव एव आश्रयति इति प्रतिपादनं, सामर्थ्यशब्दनिर्वचनं, सूत्रे समर्थग्रहणप्रयोजनं, जहत् अजहस्वार्थापक्ष निरूपणम्, उभयथापि जहस्वार्था वृत्तौ वा अजहस्वार्था वृत्तौ वा राजपुरुषादौ एकार्थी भावः सिद्ध्यति इति निरूपणम्, एवमाद्याः अंशाः विस्तरेण चर्चिताः इति शम्।